शिवोन समना भवा परमेरुख्याय दन्नदाय कृतं वसा नाचरपराकं विप्रदाके कट्ये नमः ये भूता नाम तमदयो विशाखासकपर्तनः देशाकं सहस्रयोजने वधन्वान् धर्मति ये अन्येषु विद्यन्ते पात्रेषु वदोजनानो देशाकं सहस्रयोजने वधन्वान् धर्मति गुह्य सर्वोत्तमं जातवेदसे सर्वमाता ब्रह्मपूर्ववसुरोम् अपानाजनमः अपापस्पृश्यमानो महान्तपदमानोर्भगमानो क्षुन्तपदमानो क्षतं मानो वदे पितर्मातमात्रं प्रियामानः सर्वोर्धरेजः गुरुभ्यो नमः रुद्रभागस्तञ्जस्वतेन बुधेन परोमोचपतोतेक्यपतर्वापिना कस्तकृत्यभागाः जानोभ्यो नमः सकं दृष्टजिस्वमभावः सत्योर्ध्वतन्वः प्रदेहता विरस्ता बृहस्पते प्रदेयर्थेन रक्काः मित्राकम् अपवादमानः जङ्गाभ्यो नमः विश्वं भूतं भौनं जत्रं बहुधा जातं जायमानं जदर्वोक्येतुरत्र सस्मै रुद्राय नमोऽस्तु कल्पाभ्यो नमः ऐलप्रदायव्यतः तेजाकं सहस्रयोजने वधन्वान् धर्मजीवादाभ्यो नमः प्रथमो दैत्योऽभिषको हि कुत्सर्वाण्यम्भजर्वासयातुधान्यः कवचा जन्मः नमो बिल्मिने च कवचने च नमः श्रुताय श्रुतेनाय सौमकवचा जन्मः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मिडिते अहन्तेभ्यः करन्नमः तृतीयनेत्राय नमः प्रमुञ्चदपनस्वयो रात्रियोज्यां यास्यदयास्तैषवः परातः भगो वा अस्त्राजपरो भूजाकं दशदिशोऽर्त्रावितस्रे तेजाकं सहस्रयोजने वधर्वान् दमसि ओ नमः भगवते रुद्राय नमस्कारञ्जसे ओं मूर्तिर्ये नमः नमनासकाय नमः ओं ललाटाय नमः भौमुखाय नमः गमगण्ठाय नमः वं हृदयाय नमः दें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्राम्नाभ्ये नमः यं पादाभ्यां नमः सचो जातं प्रपद्यामि सचो जाताय वै नमो नमः स्वभां भवद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविक्रणाय नमः बलविक्रणाय नमः बलाय नमः बलप्रमदनाय नमः सर्वबोधमनाय नमः मनोन्मनाय नमः पूर्वमध्यमाभ्यां नमः घोरेभ्यो घोरेभ्यो घोरघोरद्रेभ्यः सर्वेभ्यः सर्वद्रवेभ्यो नमस्ते रुद्ररूपेभ्यः महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मादिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा सुभमे सुजाजमूर्तये नमः अस्य श्रियं गायत्री स्तोत्रमहामन्त्रस्य आत्मऋषिः परमात्मा देवता अव्यक्ता गायत्री इन्दाहं संन्यासध्याने विनियोगहं सामङ्गुष्ठाभ्यां नमः हंसो मध्यमाभ्यां नमः हंसो मनाभ्यां नमः हंसो गरिष्ठाभ्यां नमः हंसः कर्तकलुष्ठाभ्यां नमः हंसः मृदयाय नमः हंसों सरसे स्वाहा हंसों सखाय वसुरो हंसों कवचाय हंसों नेत्रत्रयाय हंसों सहस्राय बडभूर्भुसुरो दिक्पदाः ध्यानम् शत्रुविदेवं तप्रापहारं पश्यामि ते सर्वजनान्तरस्तु नमामि हंस परमात्मनो वन्देहो देवालयं प्रोक्तो देवो देवस्सनातनः जय जज्ञान निर्माल्यं सोऽहं भावेन पूजयेत हंसः परमहंसः सोऽहं हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंसं धियो ब्रूयात् तं तो नाम सदा स्वाहा सम्पटमारभेद ॐ राधारमिन्द्रमवितारमिन्द्रकं हवे हवे सोऽहमकं सोरमिन्द्रं हवेन चक्रं वरोहतमिन्द्रकृस्वसनो भगवाधात्मिन्द्राः वो नमः भगवते रुद्राय ॐ पूर्वदिक्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः वो नम् वर्णस्य विद्वान् देवस्य हेडविजयश्रेष्ठाः ज्येष्ठावन्यतमसोऽजान विश्वात्वेजाकं च प्रमुख्यस्मृत वो नमः भगवते रुद्राय वो नम् आग्नेयदिक्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ मोहं सकन्नः पन्थः मे गृणोतु यस्मिन्नक्षत्रयमेतराजा यस्मिन्नेनमभ्यसञ्चन्त देवाः ओ नमः भगवते रुद्राय ॐ दक्षिणदिक्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं असुन्मन्दमेजमानवच्चस्तेनस्येत्यान्तस्करस्यान्वेषे अन्यमस्मदित्यसादित्य नमो देवी निरते तुभ्यमस्तु नमः भगवते रुद्राय ॐ भं निर्दिग्भागे नृतके नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदास्तेजमानो हविर्भिः अहेडमानो वर्णेः बोधुर्मानाय प्रमोचे वो नमः भगवते रुद्राय ॐ गं पश्चिमदिग्भागे ओं भूर्भुवस्सुवः ॐ वं आनो नियद्भिस्तदनेभिरध्वरकं सहस्रनेभिरुपयाहि यज्ञं वाजो अस्मिन् विषमादयस्वजूजुं पातस्वस्य सुदानः वो नमः भगवते रुद्राय ॐ वं वायुदिग्भागे वाजवे नमः ॐ भूर्भुवस्सुवः ॐ दें वयुगुं सोमप्रदेतव प्रजापन्तो धीमहि इन्द्राणि देवी सुभगासपत्नी वो नमः भगवते रुद्राय ॐ देवोत्तरदिक्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ नुं तमीशानं जगतस्तस्तु सस्मितं जन्मपदे होमे वयं पोषा न यथा वेदसामसत्वरतिरक्यता पारितुं स्वस्तये
चतुर्पादे ईशानाय नमः ओम भूर्भुवस्सुवः वोन्द्रां अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये परोहतो सुजोषाः संसते स्तुपदेताय विष्णुज्येष्ठ अस्माकमन्तदेवाः ओतत्पागे आकाशाय नमः ओम भूर्भुवस्सुवः वों यं श्वानमृतमुपवर्क्षरानिवेशनेच्छान सर्वदव्रताः वो नमः भूतेर्त्राय यं वों मतोत्पागे ओम भूर्भुवस्सुवः वों ओम नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय त्रातारमिन्द्रं विदानमिन्द्रं हवे हवे सोहवकं सोरमिन्द्रं हवेनचक्रं रोहतमिन्द्रकस्वस्तिरा भगवाधात्मिन्द्रः नमः शंभवे जमयो भवे नमः शंकराय च वाचरुद्राय वो नमः उदयरुद्राय ओम ओम पूर्वदिक्भागे लार्स्थानेन्द्राय नमः ओम भूर्भुवस्सुवः वों नमः शंकराय नमस्कराय नमः शिवाय रुद्राय त्वन्नाग्नेवृणस्य विद्वान् देवस्य हेडवयश्रेष्ठाः ज्येष्ठो वन्यतमस्सोजुजानो विश्वात्मेजागं च प्रमुच्यस्पदो नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय वो नमः उदयरुद्राय नमो नेत्रयोस्ताने अग्निदिक्भागे अग्नये नमः ओम भूर्भुवस्सुवः ओम जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च सुगन्धः पन्थामपि गृणोदो यस्मिन् नक्षत्रे मेदराजा यस्मिन्नेनमभ्य सञ्चन्त देवाः तदस्य यत्रकमविजायजामा नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च वो नमः भूतेर्त्राय ओम ओम कर्णयोस्ताने दक्षिणोपागे यमाय नमः नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय असन्वन्दमेजमानमित्यस्तेन स्येत्यान्दस्करस्यान्वेजयाञ्जमस्मदित्यसादेत्य नमो देवी नृते तुभ्यमस्तो नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय वो नमः भूतेर्त्राय मुखस्थाने नृतकभागे नृतके नमः ओम भूर्भुवस्सुवः वों गं नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च ब्रह्मणा वन्दमानः सदा तेजमानो हविर्भिः अहेडमानो वृणेः बोध्यर्गसुमदानाय प्रमोषेः नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय वो नमः भूतेर्त्राय गं ओं पश्चिम बाहुस्थाने पश्चिमदिक्भागे वरुणाय नमः ओम भूर्भुवस्सुवः वों महेश्वराय नमः शिवाय रुद्राय च आनो नियद्भिस्सितनेभिरद्वरकं सहस्रेभिरुपयाहि यज्ञं वाजो अस्मिन् विषुमादेस्वयोजं पातस्वस्तिभिस्सदानः नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च नमो भूतेर्त्राय वं ओं नासिकास्थाने वायुदिक्भागे वायवे नमः ओं भूर्भुवस्सुवः वों तें नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च भयुगं सोमप्रते तपः प्रजावन्तो धीमहि इन्द्राणि देवी सुभगा सुपत्नी नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च वो नमः भूतेर्त्राय वं ओं हृदयस्थाने उत्तरदिक्भागे कुबेराय नमः ओं भूर्भुवस्सुवः वों नं तपीशाय मयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च तमेधानं जगतस्तस्तु जस्पदं धेन्यन्मवसे होमेः वयं पोषानो यथा वेदसा सत्प्रतिरक्षिता पारितद्य स्वस्ये नमः शंभवे जमयो भवे च नमः शिवाय रुद्राय च वो नमः भूतेर्त्राय ओं नाभिस्थाने ईशान्यदिक्भागे ईशानाय नमः ओं भूर्भुवस्सुवः वों नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये परोहतो सुजोषाः पत्रेन्द्रज्येष्ठास्मान् अवन्ददेवाः नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च वो नमः भूतेर्त्राय त्राम्बो मूर्तिस्थाने मूर्तिदिक्भागे आकाशाय नमः ओं भूर्भुवस्सुवः वों यं नमः शंभवे च राय नमस्कराय नमः शिवाय रुद्राय च श्योनाप्रतिभवानक्षरानिवेशनेच्छान सर्वदव्रताः नमः शंभवे जमयो भवे नमः शंकराय नमस्कराय नमः शिवाय रुद्राय च वो नमः भूतेर्त्राय यं ओं पादयोस्ताने अधोदिक्भागे पृथिव्यै नमः ओम भूर्भुवस्सुवः वों अं विभोरज प्रवाहनो रौद्रेण निकेन बाहिमाः कृप ब्रह्मामावायं देह अं शिखायै नमः ओं भूर्भुवस्सुवः वों आम् अनौरौद्रेण निकेन बाहिमाः कृप ब्रह्मामावायं देह वो नमः भूतेर्त्राय आं ओं शिखाशिरसे नमः ओं भूर्भुवस्सुवः वों यं स्वात्रोऽसि प्रजात रौद्रेण निकेन बाहिमाः कृप ब्रह्मामावायं देह इं वो मूर्तये नमः ओं भूर्भुवस्सुवः वों यीं ततोऽसि विश्ववेदारौद्रेण निकेन बाहिमाः कृप ब्रह्मामावायं देह वो नमः भूतेर्त्राय इं वो ललाटाय नमः ओं भूर्भुवस्सुवः वों बुंबुसिकसिकवीरौद्रेण निकेन बाहिमाः कृप ब्रह्मामावायं
ఓ నమో భూతరుద్రాయ ఓం ఓం నేత్రాభ్యా నమః ఓం స్వః ఓం ఓం అంగారసంబారే రౌద్రేణానికేన బాహిమా క్రీం ప్రేమామాబాహుంజీ కర్ణాభ్యా నమః ఓం స్వః ఓం అరం అవస్సురసు స్వాండౌద్రేణానికేన బాహిమా క్రీం ప్రేమామాబాహుంజీ ఓ నమో భూతరుద్రాయ అరం ఓం ముఖాయ నమః ఓం స్వః ఓం అరం సుందూర్యమార్జాలీయో రౌద్రేణానికేన బాహిమా క్రీం ప్రేమామాబాహుంజీ అరం ఓం కంఠాయ నమః ఓం స్వః ఓం అలం సమ్రాట్ సుకృసానో రౌద్రేణానికేన బాహిమా క్రీం ప్రేమామాబాహుంజీ ఓ నమో భూతరుద్రాయ అలం ఓం కంఠాయ నమః ఓం స్వః ఓం లోం ప్రసజ్జోశివానో రౌద్రేణానికేన బాహిమా క్రీం ఓ నమో భూతరుద్రాయ అలం ఓం హృదయాయ నమః ఓం స్వః ఓం జేం ప్రతక్వాశ్రమస్వాండౌద్రేణానికేన బాహిమా క్రీం ప్రేమామాబాహుంజీ ఓ నమో భూతరుద్రాయ జేం ఓం నాభ్యై నమః ఓం స్వః ఓం ఐం అసముష్టోదవ్యసూత బాహిమా క్రీం ప్రేమామాబాహుంజీ ఓ నమో భూతరుద్రాయ ఐం ఓం కట్యై నమః ఓం స్వః ఓం ఓం అర్ధధామసుమర్జ్యోతి రౌద్రేణానికేన బాహిమా క్రీం ప్రేమామాబాహుంజీ ఓ నమో భూతరుద్రాయ ఓం ఓం ఊరుభ్యా నమః ఓం స్వః ఓం ఔం రౌద్రేణానికేన బాహిమా క్రీం ప్రేమామాబాహుంజీ ఓ నమో భూతరుద్రాయ ఓం జానోభ్యా నమః ఓం స్వః ఓం అం అజోస్యేకపాత్రౌద్రేణానికేన బాహిమా క్రీం ప్రేమామాబాహుంజీ ఓ నమో భూతరుద్రాయ ఓం జంఘాభ్యా నమః ఓం ఓం బుద్ధనయారౌద్రేణానికేన బాహిమా క్రీం ప్రేమామాబాహుంజీ ఓ నమో భూతరుద్రాయ ఓం పాదాభ్యా నమః సర్వపాపే ప్రముచ్యతే సర్వభూతేషు అపరాజితో భవతి తతో భూత ప్రేత పిశాచ బద్ధ బ్రహ్మ రాక్షస యక్ష యమదోత సాకిని ఢాకిని హాకిని సర్పస్వాపద తస్కరాకిని జ్వరాది ఉపద్రవాది ఉపఘ్రాతాః జ్వలంతం పశ్యంతో మాం రక్షంతో మమ యజమానకం రక్షంతో మనోజ్యోతిర్జుషధామాజ్యం విచ్ఛన్నం యజ్ఞకం సమిమం దధాతో బృహస్పతిస్తనుతామిమన్నో విశ్వే దేవా యహమాదయందాం పాదాభ్యా నమః అబోధ్యగ్నిప్రసమధాజనానాం ప్రతినిర్విభాజితే ముషాసం యహ్వాయుః ప్రభయా ముచ్చాహార ప్రభానవస్య స్రతేనాకమచ్చానాభ్యై నమః అగ్నిర్మూర్ధాజవక్కగత్పతి పృథివ్యాయం అపాగం నేతాగం శ్రీన్వతే హృదయాయ నమః దివార్ధిం పృథివ్యా వై ఈశ్వరమృతాయ ధాతమకృంగవికం సంప్రాజమదదంజనానామాసన్నావాత్రంజనేంద్రదేవాః ముఖాయ నమః ఈశానः సర్వవిద్యాన్ మృతేనాభివస్థాం పురోర్వరీయో పరివస్తే స్తయేందన్వామనవదందదేవాః యది వాపావకోసి వైశ్వానరో ఇది వావేచ్యుతోసి సంప్రజాభ్యో యజమానాయ లోకం వోర్జం పుష్టంతద్భ్యావృస్వా సరసే నమః బ్రహ్మాత్మన్పద సృజదా సమాత్మనా బధ్యేయేతి మన్నాత్మన్నిత్యామంత్రేదా తస్మై దశమగం హోత ప్రత్యశృణోతు సదస హోత భవతో దశ హోత హవైనామైషః తం వాయేతం దశ హోతకం సందం దశ హోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః ఆత్మన్నాత్మన్నిత్యామంత్రేదా తస్మై సప్తమగం హోత ప్రత్యశృణోతు స సప్తహోత భవతు సప్తహోత హవైనామైషః తం వాయేతకం సప్తహోతకం సంతం సప్తహోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః ఆత్మన్నాత్మన్నిత్యామంత్రయత తస్మై షష్ఠకం హోత ప్రత్యశృణోతు స షష్ఠోత భవతు షష్ఠోత హవైనామైషః తం వాయేతకం షష్ఠోతకం సందం షష్ఠోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః ఆత్మన్నాత్మన్నిత్యామంత్రయత తస్మై పంచమగం హోత ప్రత్యశృణోతు స పంచహోత భవతు పంచహోత హవైనామైషః తం వాయేతం పంచహోతకం సందం పంచహోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః ఆత్మన్నాత్మన్నిత్యామంత్రయత తస్మై చతుర్థకం హోత ప్రత్యశృణోతు
स चतुरहोतो भवतु चतुरहोतो हवैनामैषाः संवायेतं चतुरहोतकं सन्दं चतुरहोतेत्याचक्षते परोक्षेण परोक्षप्रियाय वै देवाः तमब्रवीद त्वं वै मेनेदिष्टकं होतः प्रत्यश्रोषि त्वयैनानाख्यातारयति तस्मान्नु हैनाकश्चतुरहोतारयित्याचक्षते तस्माच्चुश्रूषः पुत्रानाकं हृद्यतमः नेदिष्टो हृद्यतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद इत्यात्मरक्षा कर्तव्या येनेदं भूतं भवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तः तन्मे मनस्य वदङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरायतो वाचा मनसा चारुजन्ति यत्संविदं मनः सञ्चरन्ति प्राणिनस्तन्मे मनस्य वदङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदधे सुधीराः यदा पूर्वं यक्ष्मवन्तं प्रजानान् तन्मे मनस्य वदङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्न अर्थे किञ्चन कर्म क्रियते तन्मे मनस्य वदङ्कल्पमस्तु सुशारितर्स्वानि वयं मनुष्यान्मे निजते पशुभिर्वाचनीवान् उत्पदिष्टं जदचरं च विष्ठं तन्मे मनस्य वदङ्कल्पमस्तु यजोगं यस्मिन् प्रतिष्ठारचनाभाविवाराः यस्मिन् कश्चित्तकं सर्वमातं प्रजानान् तन्मे मनस्य वदङ्कल्पमस्तु यदत्र षष्ठं त्रिशतकं सुवीर्यं यज्ञश्च गुह्यन्नवनाममाख्यं दशपञ्चत्रिकं शतं यत्परं तन्मे मनस्य वदङ्कल्पमस्तु यतो दोरमदेति सर्वं तत्सप्तशतदेवेति दोरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्य वदङ्कल्पमस्तु जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वाजुस्तसूर्यस्तदुचन्द्रमास्तन्मे मनस्य वदङ्कल्पमस्तु येन द्यो पृथिवी चान्तरिक्षं च ये पर्वताः प्रतिशोदितश्च तेनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्य वदङ्कल्पमस्तु देवाये दिव्यापो ये सूर्यरश्मिभिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनस्य वदङ्कल्पमस्तु अचञ्चं च प्रमेयं च व्यक्ताव्यक्तपरं च यद् सूक्ष्मतरं ज्ञेयं तन्मे मनस्य वदङ्कल्पमस्तु एका च दशशतं च सहस्रं च युतं च नियतं च प्रियतं चात्पदं च ज्ञत्पदं च तन्मे मनस्य वदङ्कल्पमस्तु ये पञ्चदशशतकं सहस्रमयतं जत्पदं च ते अग्निचित्तेष्टकास्ताकं शरीरं तन्मे मनस्य वदङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यश्च योनं परिपश्यन्ति धीरास्तन्मे मनस्य वदङ्कल्पमस्तु शेतं धीराः पुनन्ति कवयो ब्रह्माणमेतन्वावरुणतमिन्दं स्थावरं जङ्गमं चौराकाशं तन्मे मनस्य वदङ्कल्पमस्तु परात्परतरं चैव तत्पराच्चैव यत्परं यत्परात्परतो ज्ञेयं तन्मे मनस्य वदङ्कल्पमस्तु परात्परतरं ब्रह्म तत्परात्परतो हरिः यत्परात्परतो धीशं तन्मे मनस्य वदङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्याधि महेश्वरी तन्मे मनस्य वदङ्कल्पमस्तु यो वै देवं महादेवं प्रियतः प्रणवस्तुतिः यः सर्वे सर्ववेदैश्च तन्मे मनस्य वदङ्कल्पमस्तु
प्रणवङ्कारं प्रणवं पुरुषोत्तमो ओङ्कारं प्रणवात्मानन्दन्मे मनस्सवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ऐक्ययमीश्वरः अकायो निर्गुणोऽख्यात्मा तन्मे मनस्सवसङ्कल्पमस्तु सत्यदेन ख्याजुषा चबलेन च प्रजया पशुभिर्पुष्कराख्यन्दन्मे मनस्सवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनो वर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनस्सवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ति तन्मे मनस्सवसङ्कल्पमस्तु कैलासशिखरावासै हिमवद्गिरिकन्यया नीलकण्ठं त्रिनेत्रं च तन्मे मनस्सवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तमुत विश्वतस्पाद संवाहव्यान्नमति सम्पदत्रेद्या वा पृथिवी जनयन् देवजे कस्तन्मे मनस्सवसङ्कल्पमस्तु दानदेयेत सर्वशास्त्रमयं विदुः इतिहासपुराणानां तन्मे मनस्सवसङ्कल्पमस्तु यं न महान्तमुतमानोर्भगं मानवक्षन्तमुतमानवक्षतम् मानवधे पितरं मातमातरं प्रियामानस्तनवो रुद्ररेणस्तन्मे मनस्सवसङ्कल्पमस्तु मानस्तकेतनये मान आजुषु मानो कोशमानो अश्वेतरेरजः वीरान्मानो रुद्रभामितो वधेरः विष्मन्धो नमसा विधेमथे तन्मे मनस्सवसङ्कल्पमस्तु प्रजापतेन त्वधेतान्यञ्जो विश्वा जातानि परिता बभूव यत्कामास्ते जोहमस्तन्नोऽस्तु मयक्तस्यामपतयोरजीनां तन्मे मनस्सवसङ्कल्पमस्तु अर्धकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनस्सवसङ्कल्पमस्तु कद्रुद्राज प्रचेतसे मीढिष्टमाय तव्यसे ओचेमसन्तमगं हृदे सर्वोऽप्येतरुद्रस्तस्मै रुद्राज नमोऽस्तु तन्मे मनस्सवसङ्कल्पमस्तु विसेवतस्सुरुचो वेनावः समुद्रिया उपमा अस्य विष्ठास्ततश्च योनिमसतश्च विभस्तन्मे मनस्सवसङ्कल्पमस्तु नतोर्मिषतो महित्वैकयिद्राजा जगतो बभूव ययीसे अस्यत्वपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनस्सवसङ्कल्पमस्तु आत्मदा बलदा यस्य विश्वमुपासते पृथिशं यस्य देवाः यस्य छायामृतं यच्च मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनस्सवसङ्कल्पमस्तु गान्धुराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीगं सर्वभूतानां तामेवपप्पये श्रियं तन्मे मनस्सवसङ्कल्पमस्तु यो रुद्राग्नो योऽप्सुय ओषधीश यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु तन्मे मनस्सवसङ्कल्पमस्तु नमकं जमकं चैव पुरुषसोक्तं च तथैव च महादेवेन तत्तुल्यं तन्मे मनस्सवसङ्कल्पमस्तु यैदकं सवसङ्कल्पं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनस्सवसङ्कल्पमस्तु ओ नमो भगवते रुद्राय सवसङ्कल्पकं हृदयाय नमः ओ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद सभोमिं विश्वतो वर्ता अच्छतिष्ठतसाङ्गलं पुरुषजेवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येदानः यदन्नेनातिरोहति एतावानश्च महिमा अथो ज्यायागुश्च पूरुषः पादोश्च विश्वाभूतानि त्रिपादश्चामृतं दिवि त्रिपादोर्ध्ववदेत्पुरुषः पादोस्येह भवात्मनः ततो विश्वं चक्रामदो शासनानसनेऽभि तस्मात् विराड जायत विराजो अधिपूरुषः स जातोऽच्चरित्यत पश्चात् भूमिमथो वरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युद्मत्सरद्धभिः
सप्ताश्चासन्महृदयः त्रिसप्तसमितः कृताः देवायद्यज्ञन्तन्वानाः अबद्धं पुरुषं वसुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमक्रतः तेन देवाय जन्द साध्यार्दयश्च ये तस्माद्यज्ञाः सर्वहुतः संवृतं प्रददात्यं वसोगस्तागश्चक्रे वायव्यानो आरण्यान् ग्राव्याश्च ये तस्माद्यज्ञात् सर्वहुतः अर्चः सामानयज्ञने छन्दागं जज्ञरे तस्माद् यजस्तस्मादजायत तस्मादस्माजायन्त एके च भयादतः गावो जज्ञरे तस्माज्जाता अजावयः यत्परशं जदतो कदिदाब्ज कल्पयन् वक्षञ्चमस्य गौ बाहो गावोरुपादावक्ष्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो ततश्च यद्वैश्चाः पद्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणात् प्राचुर्जायत नाभ्यासीदन्तरिक्षं शेष्णोद्यौ समवर्तत पद्भ्यां भूमिर्जसहस्रात्रात् तथा लोकागं न कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्तमदस्तु भारे सर्वाणि रूपाणि विचिन्त्यधीरः नामानि कृत्वाभिवदर्यदास्ते दाता परस्ताध्यमुदा जहार चक्रप्रविद्वान् मृदश्च दस्रः तमेवं विद्वान् अमृतयः भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयन्त देवाः तानि धर्माणि पृथवान्यासन् ते हनकं महिमानः सजन्ते यत्र पूर्वे साध्यासन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषोक्तकं सरसे स्वाहा अद्य सम्भोत पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्यात्वष्टाविदधत्रोपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतयः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् उच्यन्ते वेदसः यो देवेभ्यः आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदप्रवन्न यस्त्वेवं ब्राह्मणो विद्यात् तस्य देवा असनुपसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनो व्यात्तम् इष्टं मनुष्यान अमं मनुष्यान सर्वं मनुष्यान उत्तरनारायणकुं सखाये वदडु असुषुदान वृषभो न युद्मकना घनः क्षोभनश्चर्जनीनां सङ्क्रन्दनो निमिष एकवीरस्य तकं सेनायत्साकमिन्द्रः युधोनरिशास्तेन वृषा सशास्ते जनरङ्गभिर्वचे चकुसृष्टा सैदेन्द्रो गणेन सकं दुःस्सुमवाबाहुदद्योत्वदन्वाप्रदेहदाभिरस्ता बृहस्पते प्रदेयार्तेन रक्षाः मित्रागं न भवादमानः प्रपञ्चन्सेना प्रवरुणोधाजयन्नस्माकमेध्यविदार्थानां गोत्रविदं गोविदं मित्रवाञ्जयन्तमज्मप्रवरुणन्तमोजसा अनुमेरयत्वमिन्द्रकं जगाजगन्द्रवत्वं बलविज्ञाय सवर्प्रवेरसहस्वानभाजेदः मानवग्रहविवेरोऽभिसत्त्वातः जाजयत्रमिन्द्ररथमादिष्टगोदापि गोत्राणि दाहतागाः मानवदाजो वेरसदपञ्चरुद्राः दुश्यवरप्रतनाचारयित्योऽस्माकं सेनावतप्रयसैन्द्रासान्नेता बृहस्पतिर्दक्षिणा यज्ञः प्रजेतु सोमः देवसेनानामभिमन्यतेनाजयन्तेनामरुतो यन्वग्रेन्द्रस्य वर्ष्णवृतस्य राज्ञादित्यानां मरुतां गन्धवक्रमः मनसां भुवनस्यवानां घोषो देवानां जयतामतस्तादस्माकमिन्द्रसमृते सुत्वचे स्वस्माकं जाश्वस्ताजन्तस्माकं वेरावतरे भवन्त्वस्मानो देवावताहवेषु
उद्धर्य भगवन्नायुधान सत्वनाम भगानामहंसवित्रत्रणवाजिनामाजिनाजित्रदाराञ्जेतामेतकोशः उपप्रेतजेतारस्तरावस्कन्दवाहवः द्रोणसर्मे छत्वना दृश्यायथादरावसृष्टापरावधसर्वं जय ब्रह्मजगं सदा गच्छामित्रान् ब्रह्मसमेशाङ्गज्जनोच्चतः परमानते परमविष्टादयामि तोमस्वाराजा मूर्तये नाभिवस्थां पुरोर्वरीयो परिवस्थे सुचेन्दन्त्वापन वदन्त देवाः यत्र बाणाः सम्पदन्तु कुमाराभिषेकाय वायुद्रोणसत्रवत्राः विश्वाः सर्वैतुदसुरानजयन्ततप्रतिरदस्याप्रतिरदत्वं यतप्रतिरदं द्वितीयोः दानवाः प्रत्यवतेन यजमानो भ्रातृव्याञ्जयत्यधर्मजयमेवाभिजित सत्यं भवति तदाक्षरा विराट विराजय मौलोको विदृतावनयो लोकैर्विदृत्यादोलानाद्य प्रतिशस्यमन्दरक्यमन्दरक्यमवाग्नेत्रमाग्नेत्रेऽस्मान् रदति ओ नमः भगवते रुद्रायास्तानं प्रतिरदङ्गवजाजहं प्रतिवर्षमेकबालान्नवत्येकपदृक्तयावन्दोकृत्यास्पत्यभ्यकमकरम्बदोनाग्धर्मशर्मयजमानशर्ममेचेक एव रुद्रो न द्वितीयाचिताकुस्ते रुद्रमसत्तुञ्जुस्वेतिते रुद्रभागसात्मत्राभिगयान्युसमेतकवेश्वाजा पुरुषाय मे सुमतोत्पन्नं मे सुमुद्भेदनिधातते सुखं मे शाय मे श्यामहं भरद्रपदमख्यमदेवन्द्रियम्बकं विधानश्रेयसकरज्ञधानो वस्यसकरज्ञधानो व्यवसायातो त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनं उर्वारकं वन्दनान्वितं क्षमामृतातो एष ते रुद्रभागस्तुञ्जस्पतेन वसेन परोमोचवतोतेक्यपतत्वामनाकस्तकृतवादाः मृतपुरुषमेकबालान्निरुपदे याता एव प्रजारुद्रान्निर्वदेदे एकमतिरिक्तं यनिष्यमाना एव प्रजारुद्रान्निर्वदेदे एककपालबन्धे एकदेवरुद्रं निर्वदेनाभिकारयेदेदभिकारयेत अन्तर्वचान्पुण्योत्तरं कुर्यादेकलमुखैर्यति तद्रुद्रस्य भागधेयं यमान्तशिञ्चति एषा मे रुद्रस्य दिगोद्वाजामेव रुद्रं निर्वदेद रुद्रवापसकाया हत्येनातिशदा सौदेव सरिद्रनित्यसेत्यन्तिष्यादेमेव त्वेषेतमस्मेव सन्निधिसेदेदन्तिष्यादाकुन्दे प्रदुर्भुजातिनक्राम्यात् पतो निहनस्तेनारञ्जाहं चतुष्पदे जोहदेशवाग्नेनामग्निजोनवाग्निमत्येव जोहदे मध्यमेन मन्येन जोहदे दुःख्येष अथो खलु अन्धमेनैव हतव्यम् अन्तदेव रुद्रं निर्वदेदे एषते रुद्रभागसहस्रस्रामिकयज्ञाः श्रुत्वास्यामिकास्वदात् यावाजेशहिनस्तेकमहिनस्ते तयैवेनकं दहसमिते मेसिङ्गवैद्याः यावन्तयेव क्राम्याः पदवः तेभ्यो मेसिङ्गरो देवान् भरद्रपदमहित्याः श्रीमे वेदावाचास्तेन्द्रियं कुमिजावहित्याः मृतोन्मुक्षीमामृतादिदेवा वेददाः उत्कृन्दे मकसलिप्सन्ते मुदे कृत्वा जन्नजयदेव सङ्करोति ताद्रक्येव तदेशते रुद्रभागित्याः निर्वत्या प्रत्यक्षभाजन्ते